श्री गणेशाय नमः। अथ श्री जानकी कृतं पार्वती स्तोत्रम्। शक्तिस्वरूपे सर्वेषां सर्वाधारे गुणाश्रये सदा शङ्करयुक्ते च पतिं देहि नमोऽस्तुते। सृष्टिस्थित्यन्तरूपेण सृष्टिस्थित्यन्तरूपिणी सृष्टिस्थित्यन्तबीजानां बीजरूपे नमोऽस्तुते। हे गौरीपतिमर्मज्ञे पतिव्रतपरायणे पतिव्रते पतिरते पतिं देहि नमोऽस्तुते। सर्वमङ्गलमाङ्गल्ये सर्वमङ्गलसंयुते सर्वमङ्गलबीजे च नमस्ते सर्वमङ्गले। सर्वप्रिये सर्वबीजे सर्व अशुभविनाशिनी सर्वेशे सर्वजनके नमस्ते शङ्करप्रिये। परमात्मस्वरूपे च नित्यरूपे सनातनी साकारे च निराकारे सर्वरूपे नमोऽस्तुते। क्षुत्तृष्णेच्छादया श्रद्धा निद्रा तन्द्रा स्मृतिः क्षमा एतास्तव कलाः सर्वाः नारायणि नमोऽस्तुते। लज्जा मेधा तुष्टिपुष्टि शान्तिसम्पत्तिवृद्धयः एतास्त्वकलाः सर्वाः सर्वरूपे नमोऽस्तुते। दृष्टादृष्टस्वरूपे च तयोर्बीजफलप्रदे सर्वानिर्वचनीये च महामाये नमोऽस्तुते। शिवे शङ्कर सौभाग्य युक्ते सौभाग्यदायिनी हरिं कान्तं च सौभाग्यं देहि देवी नमोऽस्तुते। स्तोत्रणानेन याः स्तुत्वा समाप्तिदिवसे शिवां नमन्ति परया भक्त्या ता लभन्ति हरिं पतिम् इह कान्तसुखं भुक्त्वा पतिं प्राप्य परात्परम् दिव्यं स्यन्दनमारुह्य यान्त्यन्ते कृष्णसन्निधिम्। अथ श्री पार्वती पञ्चकम्। धराधरेन्द्रनन्दिनी शशाङ्कमौलिसङ्गिनी सुरेशशक्तिवर्धिनी नितान्तकान्तकामिनी निशाचरेन्द्रमर्दिनी त्रिशूलशूलधारिणी मनोव्यथाविदारिणी शिवं तनोतु पार्वती। भुजङ्गतल्पशायिनी महोग्रकान्तभामिनी प्रकाशपुञ्जदामिनी विचित्रचित्रकारिणी प्रचण्डशत्रुधर्षिणी दयाप्रवाहवर्षिणी सदा सौभाग्यदायिनी शिवं तनोतु पार्वती। प्रकृष्टसृष्टिकारिका प्रचण्डनृत्यनर्तिका पिनाकपाणिधारिका गिरीशशृङ्गमालिका समस्तभक्तपालिका पीयूषपूर्णवर्षिका कुभाग्यरेखमार्जिका शिवं तनोतु पार्वती। तपश्चरी कुमारिका जगत्परा प्रहेलिका विशुद्धभावसाधिका सुधासरित्प्रवाहिका प्रयत्नपक्षपोषिका सदार्तिभावतोषिका शनिग्रहादितर्जिका शिवं तनोतु पार्वती। शुभङ्करी शिवङ्करी विभाकरी निशाचरी
नभश्चरी धराचरी समस्तसृष्टिसञ्चरी तमोहरि मनोहरि मृगाङ्कमौलिसुन्दरी सदोग्रतापसञ्चरी शिवं तनोतु पार्वती पार्वती पञ्चकं नित्यं धीयते या कुमारिका दुष्कृतं निखिलं हत्वा वरं प्राप्नोति सुन्दरम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। अथ श्री उमामहेश्वर स्तोत्रम्। उमा भगवती येयं ब्रह्मविद्येति कीर्तिता रूपयौवनसम्पन्ना वधूर्भूत्वात्र सा स्थिता नानाजातिवधूनां हि बिम्बभूता महेश्वरी यस्याः प्रसादतः सर्वः स्वर्गं मोक्षं च गच्छति इह लोके सुखं तद्वन् जन्तुर्देवादिकोऽपि वा ब्रह्मा विष्णुस्तथा रुद्रो शक्राद्याः सर्वदेवताः कटाक्षपाततो यस्या भवन्ति न भवन्ति च पीनान्नतस्तनी प्रौढौ जघना च कृशोदरी चन्द्राननामीननेत्रा केशभ्रमरमण्डिता सर्वाङ्गसुन्दरी देवी धैर्यपुञ्जविनाशिनी काञ्चीगुणेन चित्रेण वलयाङ्गदनूपुरे हरिमुक्तादिसञ्जातैः कण्ठाद्याभरणैरपि मुकुटेनापि चित्रेण कुण्डलाद्यैः सहस्रशः विराजिता ह्यनोपम्य रूपाभूषणभूषणा जननी सर्वजगतो द्वष्ट्यवर्षा चिरन्तनी तया समेतं पुरुषं तत्पतिं तद्गुणाधिकं ब्रह्मादीनां प्रभुं नाना सर्वभूषणभूषितं द्विपिचरमावृतं शश्वत् अथवापि दिगम्बरं भस्मोद्धूलितसर्वाङ्गं ब्रह्ममूर्घौघमालिनं तथैव चन्द्रखण्डेन विराजितजटातटं गङ्गाधरं स्मेरमुखं गोक्षीरधवलोज्ज्वलं कन्दर्पकोटिसदृशं सूर्यकोटिसमप्रभं सृष्टिस्थित्यन्तकारणं सृष्टिस्थित्यन्तवर्जितं पूर्णेन्दुवेदनाम्भोजं सूर्यसोमाग्निवर्चसं सर्वाङ्गसुन्दरं कम्बुग्रीवं चातिमनोहरम् आजानुबाहुं पुरुषं नागयज्ञोपवीतिनं पद्मासनसमासीनं नासाग्रन्यस्तलोचनं वामदेवं महादेवं गुरूणां प्रथमं गुरुं स्वयं ज्योतिः स्वरूपं तम् आनन्दात्मानमद्वयं यतो हिरण्यगर्भोऽयं विराजो जनकः पुमान् जातः समस्तदेवानाम् अन्येषां च नियामकः नीलकण्ठममुं देवं विश्वेशं पापनाशनं हृदि पद्मेऽथवा सूर्ये वहनौ वा चन्द्रमण्डले कैलासादिगिरौ वापि चिन्तयेद्योगमाश्रितः एवं चिन्तयतस्तस्य योगिनो मानसं स्थिरं यदा जातं तदा सर्व प्रपञ्चरहितं शिवं प्रपञ्चकरणं देवम् अवाङ्मनसगोचरं
प्रयाति स्वात्मना योगी पुरुषं दिव्यमद्भुतं तमसः स्वात्ममोहस्य परं तेन विवर्जितं साक्षिणं सर्वबुद्धीनां बुद्ध्यादिपरिवर्जितम् उमासहायो भगवान् सगुणः परिकीर्तितः निर्गुणश्च स एवायं न यतोऽन्योऽस्ति कश्चन ब्रह्मा विष्णुस्तथा रुद्रः शक्रो देवसमन्वितम् अग्निः सूर्यस्तथाकाशः कालः सृष्ट्यादिकारणम् एकादशेन्द्रियाण्यन्तः करणं च चतुर्विधं प्राणाः पञ्चमहाभूत पञ्चकेन समन्विताः दिशश्च प्रदिशस्तद्वद् उपरिष्टादधोऽपि च स्वेदजादीनि भूतानि ब्रह्माण्डं च विराड्वपुः विराड् हिरण्यगर्भश्च जीव ईश्वर एव च माया तत्कार्यमखिलं वर्तते सदसच्च यच्च भूतं यच्च भव्यं तत्सर्वं स महेश्वरः। अथ श्री शिवपार्वती स्तोत्रम्। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चिविष्णुविन्द्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुख्यैरभिवन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्जररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यामतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्याम् अशुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसंभृताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां रथवाहनाभ्यां रवीन्दुवैश्वानरलोचनाभ्यां राकाशशाङ्काभमुखाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां
जनार्दनाब्जोद्भवपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्वच्छदामल्लिकदामभृद्भ्यां शोभावती शान्तवतीश्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्धहृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां स्तोत्रं त्रिसन्ध्यां शिवपार्वतीभ्यां भक्त्या पठेद्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। श्रीशङ्कर पार्वती देव्यार्पणमस्तु। अथ श्री जानकी कृतं पार्वती स्तोत्रम्। शक्तिस्वरूपे सर्वेषां सर्वाधारे गुणाश्रये सदा शङ्करयुक्ते च पतिं देहि नमोऽस्तु ते। सृष्टिस्थित्यन्तरूपेण सृष्टिस्थित्यन्तरूपिणी सृष्टिस्थित्यन्तबीजानां बीजरूपे नमोऽस्तु ते। हे गौरी पतिमर्मज्ञे पतिव्रतपरायणे पतिव्रते पतिरते पतिं देहि नमोऽस्तु ते। सर्वमङ्गलमाङ्गल्ये सर्वमङ्गलसंयुते सर्वमङ्गलबीजे च नमस्ते सर्वमङ्गले सर्वप्रिये सर्वबीजे सर्व अशुभविनाशिनी सर्वेशे सर्वजनके नमस्ते शङ्करप्रिये परमात्मस्वरूपे च नित्यरूपे सनातनी साकारे च निराकारे सर्वरूपे नमोऽस्तु ते। क्षुत्तृष्णेच्छादया श्रद्धा निद्रा तन्द्रा स्मृतिः क्षमा एतास्तव कलाः सर्वाः नारायणि नमोऽस्तु ते। लज्जा मेधा तुष्टिपुष्टि शान्तिसम्पत्तिवृद्धयः एतास्त्वकलाः सर्वाः सर्वरूपे नमोऽस्तु ते। दृष्टादृष्टस्वरूपे च तयोर्बीजफलप्रदे सर्वानिर्वचनीये च महामाये नमोऽस्तु ते। शिवे शङ्कर सौभाग्य युक्ते सौभाग्यदायिनी हरिं कान्तं च सौभाग्यं देहि देवी नमोऽस्तु ते। स्तोत्रणानेन याः स्तुत्वा समाप्तिदिवसे शिवां नमन्ति परया भक्त्या ता लभन्ति हरिं पतिम् इह कान्तसुखं भुक्त्वा पतिं प्राप्य परात्परं दिव्यं स्यन्दनमारुह्य यान्त्यन्ते कृष्णसन्निधिम्। अथ श्री पार्वती पञ्चकम्। धराधरेन्द्रनन्दिनी शशाङ्कमौलिसङ्गिनी सुरेशशक्तिवर्धिनी नितान्तकान्तकामिनी निशाचरेन्द्रमर्दिनी त्रिशूलशूलधारिणी मनोव्यथाविदारिणी शिवं तनोतु पार्वती। भुजङ्गतल्पशायिनी महोग्रकान्तभामिनी प्रकाशपुञ्जदामिनी विचित्रचित्रकारिणी
प्रचण्डशत्रुधर्षिणि दयाप्रवाहवर्षिणि सदा सौभाग्यदायिनि शिवं तनोतु पार्वती प्रकृष्टसृष्टिकारिका प्रचण्डनृत्यनर्तिका पिनाकपाणिधारिका गिरीशशृङ्गमालिका समस्तभक्तपालिका पीयूषपूर्णवर्षिका कुभाग्यरेखमार्जिका शिवं तनोतु पार्वती तपश्चरी कुमारिका जगत्परा प्रहेलिका विशुद्धभावसाधिका सुधासरित्प्रवाहिका प्रयत्नपक्षपोषिका सदार्तिभावतोषिका शनिग्रहादितर्जिका शिवं तनोतु पार्वती शुभङ्करी शिवङ्करी विभाकरी निशाचरी नभश्चरी धराचरी समस्तसृष्टिसञ्चरी तमोहरि मनोहरि मृगाङ्कमौलिसुन्दरी सदोग्रतापसञ्चरी शिवं तनोतु पार्वती पार्वती पञ्चकं नित्यं धीयते या कुमारिका दुष्कृतं निखिलं हत्वा वरं प्राप्नोति सुन्दरम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम् अथ श्री उमामहेश्वर स्तोत्रम् उमा भगवती येयं ब्रह्मविद्येति कीर्तिता रूपयौवनसम्पन्ना वधूर्भूत्वात्र सा स्थिता नानाजातिवधूनां हि बिम्बभूता महेश्वरी यस्याः प्रसादतः सर्वः स्वर्गं मोक्षं च गच्छति इह लोके सुखं तद्वन् जन्तुर्देवादिकोऽपि वा ब्रह्मा विष्णुस्तथा रुद्रो शक्राद्याः सर्वदेवताः कटाक्षपाततो यस्या भवन्ति न भवन्ति च पीनान्नतस्तनी प्रौढौ जघना च कृशोदरी चन्द्राननामीननेत्रा केशभ्रमरमण्डिता सर्वाङ्गसुन्दरी देवी धैर्यपुञ्जविनाशिनी काञ्चीगुणेन चित्रेण वलयाङ्गदनूपुरे हरिमुक्तादिसञ्जातैः कण्ठाद्याभरणैरपि मुकुटेनापि चित्रेण कुण्डलाद्यैः सहस्रशः विराजिता ह्यनोपम्य रूपाभूषणभूषणा जननी सर्वजगतो द्वष्ट्यवर्षा चिरन्तनी तया समेतं पुरुषं तत्पतिं तद्गुणाधिकं ब्रह्मादीनां प्रभुं नाना सर्वभूषणभूषितं द्विपिचरमावृतं शश्वत् अथवापि दिगम्बरं भस्मोद्धूलितसर्वाङ्गं ब्रह्ममूर्घौघमालिनं तथैव चन्द्रखण्डेन विराजितजटातटं गङ्गाधरं स्मेरमुखं गोक्षीरधवलोज्ज्वलं कन्दर्पकोटिसदृशं सूर्यकोटिसमप्रभं सृष्टिस्थित्यन्तकारणं सृष्टिस्थित्यन्तवर्जितं पूर्णेन्दुवेदनाम्भोजं सूर्यसोमाग्निवर्चसं सर्वाङ्गसुन्दरं कम्बुग्रीवं चातिमनोहरम् आजानुबाहुं पुरुषं नागयज्ञोपवीतिनं
पद्मासनसमासीनं नासाग्रण्यस्तलोचनं वामदेवं महादेवं गुरूणां प्रथमं गुरुं स्वयं ज्योतिः स्वरूपं तं आनन्दात्मानमद्वयं यतो हिरण्यगर्भोऽयं विराजो जनकः पुमान् जातः समस्तदेवानाम् अन्येषां च नियामकः नीलकण्ठममुं देवं विश्वेशं पापनाशनं हृदि पद्मेऽथवा सूर्ये वहनौ वा चन्द्रमण्डले कैलासादिगिरौ वापि चिन्तयेद्योगमाश्रितः एवं चिन्तयतस्तस्य योगिनो मानसं स्थिरं यदा जातं तदा सर्व प्रपञ्चरहितं शिवं प्रपञ्चकरणं देवम् अवाङ्मनसगोचरं प्रयाति स्वात्मना योगी पुरुषं दिव्यमद्भुतं तमसः स्वात्ममोहस्य परं तेन विवर्जितं साक्षिणं सर्वबुद्धीनां बुद्ध्यादिपरिवर्जितम् उमासहायो भगवान् सगुणः परिकीर्तितः निर्गुणश्च स एवायं न यतोऽन्योऽस्ति कश्चन ब्रह्मा विष्णुस्तथा रुद्रः शक्रो देवसमन्वितम् अग्निः सूर्यस्तथाकाशः कालः सृष्ट्यादिकारणम् एकादशेन्द्रियाण्यन्तः करणं च चतुर्विधम् प्राणाः पञ्चमहाभूत पञ्चकेन समन्विताः दिशश्च प्रदिशस्तद्वद् उपरिष्टादधोऽपि च स्वेदजादीनि भूतानि ब्रह्माण्डं च विराड्वपुः विराड् हिरण्यगर्भश्च जीव ईश्वर एव च माया तत्कार्यमखिलं वर्तते सदसच्च यच्च भूतं यच्च भव्यं तत्सर्वं स महेश्वरः। अथ श्री शिवपार्वती स्तोत्रम्। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चिविष्णुविन्द्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुख्यैरभिवन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्जररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यामतिसुन्दराभ्यां अत्यन्तमासक्तहृदम्बुजाभ्यां अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां
नमः शिवाभ्यां कलिनाशनाभ्यां कंकालकल्याणवपुरधराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्याम् अशुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसम्भृताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां रथवाहनाभ्यां रवीन्दुवैश्वानरलोचनाभ्यां राकाशशाङ्काभमुखाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाब्जोद्भवपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्वच्छदामल्लिकदामभृद्भ्यां शोभावती शान्तवतीश्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्धहृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां स्तोत्रं त्रिसन्ध्यां शिवपार्वतीभ्यां भक्त्या पठेद्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। श्रीशङ्कर पार्वती देव्यार्पणमस्तु। अथ श्री जानकी कृतं पार्वती स्तोत्रम्। शक्तिस्वरूपे सर्वेषां सर्वाधारे गुणाश्रये सदा शङ्करयुक्ते च पतिं देहि नमोऽस्तुते। सृष्टिस्थित्यन्तरूपेण सृष्टिस्थित्यन्तरूपिणी सृष्टिस्थित्यन्तबीजानां बीजरूपे नमोऽस्तुते। हे गौरी पतिमर्मज्ञे पतिव्रतपरायणे पतिव्रते पतिरते पतिं देहि नमोऽस्तुते। सर्वमङ्गलमाङ्गल्ये सर्वमङ्गलसंयुते सर्वमङ्गलबीजे च नमस्ते सर्वमङ्गले। सर्वप्रिये सर्वबीजे सर्व अशुभविनाशिनी सर्वेशे सर्वजनके नमस्ते शङ्करप्रिये। परमात्मस्वरूपे च नित्यरूपे सनातनी साकारे च निराकारे सर्वरूपे नमोऽस्तुते। क्षुत्तृष्णेच्छादया श्रद्धा निद्रा तन्द्रा स्मृतिः क्षमा एतास्तव कलाः सर्वाः नारायणि नमोऽस्तुते। लज्जा मेधा तुष्टिपुष्टि शान्तिसम्पत्तिवृद्धयः एतास्त्वकलाः सर्वाः सर्वरूपे नमोऽस्तुते। दृष्टादृष्टस्वरूपे च तयोर्बीजफलप्रदे सर्वानिर्वचनीये च महामाये नमोऽस्तुते। शिवे शङ्कर सौभाग्य युक्ते सौभाग्यदायिनी हरिं कान्तं च सौभाग्यं देहि देवी नमोऽस्तुते।
स्तोत्रणानेन याः स्तुत्वा समाप्तिदिवसे शिवां नमन्ति परया भक्त्या ता लभन्ति हरिं पतिम् इह कान्तसुखं भुक्त्वा पतिं प्राप्य परात् परम् दिव्यं स्यन्दनमारुह्य यान्त्यन्ते कृष्णसन्निधिम्। अथ श्री पार्वती पञ्चकम्। धराधरेन्द्रनन्दिनी शशाङ्कमौलिसङ्गिनी सुरेशशक्तिवर्धिनी नितान्तकान्तकामिनी निशाचरेन्द्रमर्दिनी त्रिशूलशूलधारिणी मनोव्यथाविदारिणी शिवं तनोतु पार्वती। भुजङ्गतल्पशायिनी महोग्रकान्तभामिनी प्रकाशपुञ्जदामिनी विचित्रचित्रकारिणी प्रचण्डशत्रुधर्षिणी दयाप्रवाहवर्षिणी सदा सौभाग्यदायिनी शिवं तनोतु पार्वती। प्रकृष्टसृष्टिकारिका प्रचण्डनृत्यनर्तिका पिनाकपाणिधारिका गिरीशशृङ्गमालिका समस्तभक्तपालिका पीयूषपूर्णवर्षिका कुभाग्यरेखमार्जिका शिवं तनोतु पार्वती। तपश्चरी कुमारिका जगत्परा प्रहेलिका विशुद्धभावसाधिका सुधासरित्प्रवाहिका प्रयत्नपक्षपोषिका सदार्तिभावतोषिका शनिग्रहादितर्जिका शिवं तनोतु पार्वती। शुभङ्करी शिवङ्करी विभाकरी निशाचरी नभश्चरी धराचरी समस्तसृष्टिसञ्चरी तमोहरी मनोहरी मृगाङ्कमौलिसुन्दरी सदोग्रतापसञ्चरी शिवं तनोतु पार्वती। पार्वती पञ्चकं नित्यं धीयते या कुमारिका दुष्कृतं निखिलं हत्वा वरं प्राप्नोति सुन्दरम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। अथ श्री उमामहेश्वर स्तोत्रम्। उमा भगवती येयं ब्रह्मविद्येति कीर्तिता रूपयौवनसम्पन्ना वधूर्भूत्वात्र सा स्थिता नानाजातिवधूनां हि बिम्बभूता महेश्वरी यस्याः प्रसादतः सर्वः स्वर्गं मोक्षं च गच्छति। इह लोके सुखं तद्वन् जन्तुर्देवादिकोऽपि वा ब्रह्मा विष्णुस्तथा रुद्रो शक्राद्याः सर्वदेवताः कटाक्षपाततो यस्या भवन्ति न भवन्ति च पीनान्नतस्तनी प्रौढौ जघना च कृशोदरी चन्द्राननामीननेत्रा केशभ्रमरमण्डिता सर्वाङ्गसुन्दरी देवी धैर्यपुञ्जविनाशिनी काञ्चीगुणेन चित्रेण वलयाङ्गदनूपुरे हरिमुक्तादिसञ्जातैः कण्ठाद्याभरणैरपि मुकुटेनापि चित्रेण कुण्डलाद्यैः सहस्रशः विराजिता ह्यनोपम्य रूपाभूषणभूषणा जननी सर्वजगतो द्वष्ट्यवर्षा चिरन्तनी
तया समेतं पुरुषं तत्पतिं तद्गुणाधिकं ब्रह्मादीनां प्रभुं नाना सर्वभूषणभूषितं द्विपिचरमावृतं शश्वत् अथवापि दिगम्बरं भस्मोद्धूलितसर्वाङ्गं ब्रह्ममूर्धौघमालिनं तथैव चन्द्रखण्डेन विराजितजटातटं गङ्गाधरं स्मेरमुखं गोक्षीरधवलोज्ज्वलं कन्दर्पकोटिसदृशं सूर्यकोटिसमप्रभं सृष्टिस्थित्यन्तकारणं सृष्टिस्थित्यन्तवर्जितं पूर्णेन्दुवेदनाम्भोजं सूर्यसोमाग्निवर्चसं सर्वाङ्गसुन्दरं कम्बुग्रीवं चातिमनोहरम् आजानुबाहुं पुरुषं नागयज्ञोपवीतिनं पद्मासनसमासीनं नासाग्रन्यस्तलोचनं वामदेवं महादेवं गुरूणां प्रथमं गुरुं स्वयं ज्योतिः स्वरूपं तम् आनन्दात्मानमद्वयं यतो हिरण्यगर्भोऽयं विराजो जनकः पुमान् जातः समस्तदेवानाम् अन्येषां च नियामकः नीलकण्ठममुं देवं विश्वेशं पापनाशनं हृदि पद्मेऽथवा सूर्ये वहनौ वा चन्द्रमण्डले कैलासादिगिरौ वापि चिन्तयेद्योगमाश्रितः एवं चिन्तयतस्तस्य योगिनो मानसं स्थिरं यदा जातं तदा सर्व प्रपञ्चरहितं शिवं प्रपञ्चकरणं देवम् अवाङ्मनसगोचरं प्रयाति स्वात्मना योगी पुरुषं दिव्यमद्भुतं तमसः स्वात्ममोहस्य परं तेन विवर्जितं साक्षिणं सर्वबुद्धीनां बुद्ध्यादिपरिवर्जितं उमासहायो भगवान् सगुणः परिकीर्तितः निर्गुणश्च स एवायं न यतोऽन्योऽस्ति कश्चन ब्रह्मा विष्णुस्तथा रुद्रः शक्रो देवसमन्वितम् अग्निः सूर्यस्तथाकाशः कालः सृष्ट्यादिकारणम् एकादशेन्द्रियाण्यन्तः करणं च चतुर्विधं प्राणाः पञ्चमहाभूत पञ्चकेन समन्विताः दिशश्च प्रदिशस्तद्वद् उपरिष्टादधोऽपि च स्वेदजादीनि भूतानि ब्रह्माण्डं च विराड्वपुः विराड् हिरण्यगर्भश्च जीव ईश्वर एव च माया तत्कार्यमखिलं वर्तते सदसच्च यच्च भूतं यच्च भव्यं तत्सर्वं स महेश्वरः। अथ श्री शिवपार्वती स्तोत्रम्। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्यावृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चि विष्णुविन्द्रसुपूजिताभ्यां
विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुख्यैरभिवन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्जररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यामतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुरधराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्याम् अशुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसंभृताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां रथवाहनाभ्यां रवीन्दुवैश्वानरलोचनाभ्यां राकाशशाङ्काभमुखाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाब्जोद्भवपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्वच्छदामल्लिकदामभृद्भ्यां शोभावती शान्तवतीश्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्धहृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां भक्त्या पठेद्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। श्रीशङ्कर पार्वती देव्यार्पणमस्तु। अथ श्री जानकी कृतं पार्वती स्तोत्रम्। शक्तिस्वरूपे सर्वेषां सर्वाधारे गुणाश्रये सदा शङ्करयुक्ते च पतिं देहि नमोऽस्तु ते। सृष्टिस्थित्यन्तरूपेण सृष्टिस्थित्यन्तरूपिणी सृष्टिस्थित्यन्तबीजानां बीजरूपे नमोऽस्तु ते। हे गौरी पतिमर्मज्ञे पतिव्रतपरायणे पतिव्रते पतिरते पतिं देहि नमोऽस्तु ते। सर्वमङ्गलमाङ्गल्ये सर्वमङ्गलसंयुते सर्वमङ्गलबीजे च नमस्ते सर्वमङ्गले। सर्वप्रिये सर्वबीजे सर्व अशुभविनाशिनी सर्वेशे सर्वजनके
नमस्ते शङ्करप्रिये परमात्मस्वरूपे च नित्यरूपे सनातनी साकारे च निराकारे सर्वरूपे नमोऽस्तुते। क्षुत्तृष्णेच्छादया श्रद्धा निद्रा तन्द्रा स्मृतिः क्षमा एतास्तव कलाः सर्वाः नारायणि नमोऽस्तुते। लज्जा मेधा तुष्टिपुष्टि शान्ति सम्पत्ति वृद्धयः एतास्त्वकलाः सर्वाः सर्वरूपे नमोऽस्तुते। दृष्टादृष्टस्वरूपे च तयोर्बीजफलप्रदे सर्वानिर्वचनीये च महामाये नमोऽस्तुते। शिवे शङ्कर सौभाग्य युक्ते सौभाग्यदायिनि हरिं कान्तं च सौभाग्यं देहि देवि नमोऽस्तुते। स्तोत्रणानेन याः स्तुत्वा समाप्तिदिवसे शिवां नमन्ति परया भक्त्या ता लभन्ति हरिं पतिम् इह कान्तसुखं भुक्त्वा पतिं प्राप्य परात्परं दिव्यं स्यन्दनमारुह्य यान्त्यन्ते कृष्णसन्निधिम्। अथ श्री पार्वती पञ्चकम्। धराधरेन्द्रनन्दिनी शशाङ्कमौलिसङ्गिनी सुरेशशक्तिवर्धिनी नितान्तकान्तकामिनी निशाचरेन्द्रमर्दिनी त्रिशूलशूलधारिणी मनोव्यथाविदारिणी शिवं तनोतु पार्वती। भुजङ्गतल्पशायिनी महोग्रकान्तभामिनी प्रकाशपुञ्जदामिनी विचित्रचित्रकारिणी प्रचण्डशत्रुधर्षिणी दयाप्रवाहवर्षिणी सदा सौभाग्यदायिनी शिवं तनोतु पार्वती। प्रकृष्टसृष्टिकारिका प्रचण्डनृत्यनर्तिका पिनाकपाणिधारिका गिरीशशृङ्गमालिका समस्तभक्तपालिका पीयूषपूर्णवर्षिका कुभाग्यरेखमार्जिका शिवं तनोतु पार्वती। तपश्चरी कुमारिका जगत्परा प्रहेलिका विशुद्धभावसाधिका सुधासरित्प्रवाहिका प्रयत्नपक्षपोषिका सदार्तिभावतोषिका शनिग्रहादितर्जिका शिवं तनोतु पार्वती। शुभङ्करी शिवङ्करी विभाकरी निशाचरी नभश्चरी धराचरी समस्तसृष्टिसञ्चरी तमोहरी मनोहरी मृगाङ्कमौलिसुन्दरी सदोग्रतापसञ्चरी शिवं तनोतु पार्वती। पार्वती पञ्चकं नित्यं धीयते या कुमारिका दुष्कृतं निखिलं हत्वा वरं प्राप्नोति सुन्दरम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। अथ श्री उमामहेश्वर स्तोत्रम्। उमा भगवती येयं ब्रह्मविद्येति कीर्तिता रूपयौवनसम्पन्ना वधूर्भूत्वात्र सा स्थिता। नानाजातिवधूनां हि बिम्बभूता महेश्वरी यस्याः प्रसादतः सर्वः
स्वर्गं मोक्षं च गच्छति। इह लोके सुखं तद्वन् जन्तुर्देवादिकोऽपि वा। ब्रह्मा विष्णुस्तथा रुद्रो शक्राद्याः सर्वदेवताः। कटाक्षपाततो यस्या भवन्ति न भवन्ति च। पीनान्नतस्तनी प्रौढौ जघना च कृशोदरी। चन्द्राननामीननेत्रा केशभ्रमरमण्डिता। सर्वाङ्गसुन्दरी देवी धैर्यपुञ्जविनाशिनी। काञ्चीगुणेन चित्रेण वलयाङ्गदनूपुरे। हरिमुक्तादिसञ्जातैः कण्ठाद्याभरणैरपि। मुकुटेनापि चित्रेण कुण्डलाद्यैः सहस्रशः। विराजिता ह्यनोपम्य रूपाभूषणभूषणा। जननी सर्वजगतो द्वष्ट्यवर्षा चिरन्तनी। तया समेतं पुरुषं तत्पतिं तद्गुणाधिकं। ब्रह्मादीनां प्रभुं नाना सर्वभूषणभूषितं। द्विपिचरमावृतं शश्वत् अथवापि दिगम्बरं। भस्मोद्धूलितसर्वाङ्गं ब्रह्ममूर्घौघमालिनं। तथैव चन्द्रखण्डेन विराजितजटातटं। गङ्गाधरं स्मेरमुखं गोक्षीरधवलोज्ज्वलं। कन्दर्पकोटिसदृशं सूर्यकोटिसमप्रभं। सृष्टिस्थित्यन्तकारणं सृष्टिस्थित्यन्तवर्जितं। पूर्णेन्दुवेदनाम्भोजं सूर्यसोमाग्निवर्चसं। सर्वाङ्गसुन्दरं कम्बुग्रीवं चातिमनोहरम्। आजानुबाहुं पुरुषं नागयज्ञोपवीतिनं। पद्मासनसमासीनं नासाग्रन्यस्तलोचनं। वामदेवं महादेवं गुरूणां प्रथमं गुरुं। स्वयं ज्योतिः स्वरूपं तं आनन्दात्मानमद्वयं। यतो हिरण्यगर्भोऽयं विराजो जनकः पुमान्। जातः समस्तदेवानां अन्येषां च नियामकः। नीलकण्ठममुं देवं विश्वेशं पापनाशनं। हृदि पद्मेऽथवा सूर्ये वहनौ वा चन्द्रमण्डले। कैलासादिगिरौ वापि चिन्तयेद्योगमाश्रितः। एवं चिन्तयतस्तस्य योगिनो मानसं स्थिरम्। यदा जातं तदा सर्वप्रपञ्चरहितं शिवं। प्रपञ्चकरणं देवम् अवाङ्मनसगोचरं। प्रयाति स्वात्मना योगी पुरुषं दिव्यमद्भुतं। तमसः स्वात्ममोहस्य परं तेन विवर्जितं। साक्षिणं सर्वबुद्धीनां बुद्ध्यादिपरिवर्जितं। उमासहायो भगवान् सगुणः परिकीर्तितः। निर्गुणश्च स एवायं न यतोऽन्योऽस्ति कश्चन। ब्रह्मा विष्णुस्तथा रुद्रः शक्रो देवसमन्वितम्। अग्निः सूर्यस्तथाकाशः कालः सृष्ट्यादिकारणम्। एकादशेन्द्रियाण्यन्तः करणं च चतुर्विधम्। प्राणाः पञ्चमहाभूत पञ्चकेन समन्विताः। दिशश्च प्रदिशस्तद्वद् उपरिष्टादधोऽपि च। स्वेदजादीनि भूतानि ब्रह्माण्डं च विराड्वपुः। विराड् हिरण्यगर्भश्च
जीव ईश्वर एव च माया तत्कार्यमखिलं वर्तते सदसच्च यच्च भूतं यच्च भव्यं तत्सर्वं स महेश्वरः। अथ श्री शिव पार्वती स्तोत्रम्। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शङ्कर पार्वतीभ्यां। नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्कर पार्वतीभ्यां। नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चि विष्णुविन्द्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्कर पार्वतीभ्यां। नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुख्यैरभिवन्दिताभ्यां नमो नमः शङ्कर पार्वतीभ्यां। नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्जररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्कर पार्वतीभ्यां। नमः शिवाभ्यामतिसुन्दराभ्यां अत्यन्तमासक्तहृदम्बुजाभ्यां अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्कर पार्वतीभ्यां। नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शङ्कर पार्वतीभ्यां। नमः शिवाभ्याम् अशुभापहाभ्यां अशेषलोकैकविशेषिताभ्यां अकुण्ठिताभ्यां स्मृतिसंभृताभ्यां नमो नमः शङ्कर पार्वतीभ्यां। नमः शिवाभ्यां रथवाहनाभ्यां रवीन्दुवैश्वानरलोचनाभ्यां राकाशशाङ्काभमुखाम्बुजाभ्यां नमो नमः शङ्कर पार्वतीभ्यां। नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाब्जोद्भवपूजिताभ्यां नमो नमः शङ्कर पार्वतीभ्यां। नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्वच्छदामल्लिकदामभृद्भ्यां शोभावती शान्तवतीश्वराभ्यां नमो नमः शङ्कर पार्वतीभ्यां। नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्धहृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्कर पार्वतीभ्यां। स्तोत्रं त्रिसन्ध्यां शिवपार्वतीभ्यां भक्त्या पठेद्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति।
श्री शंकर पार्वती देव्यार्पणमस्तु। अथ श्री जानकी कृतं पार्वती स्तोत्रम्। शक्तिस्वरूपे सर्वेषां सर्वाधारे गुणाश्रये सदा शङ्करयुक्ते च पतिं देहि नमोऽस्तुते। सृष्टिस्थित्यन्तरूपेण सृष्टिस्थित्यन्तरूपिणी सृष्टिस्थित्यन्तबीजानां बीजरूपे नमोऽस्तुते। हे गौरीपतिमर्मज्ञे पतिव्रतपरायणे पतिव्रते पतिरते पतिं देहि नमोऽस्तुते। सर्वमङ्गलमाङ्गल्ये सर्वमङ्गलसंयुते सर्वमङ्गलबीजे च नमस्ते सर्वमङ्गले। सर्वप्रिये सर्वबीजे सर्व अशुभविनाशिनी सर्वेशे सर्वजनके नमस्ते शङ्करप्रिये। परमात्मस्वरूपे च नित्यरूपे सनातनी साकारे च निराकारे सर्वरूपे नमोऽस्तुते। क्षुत्तृष्णेच्छादया श्रद्धा निद्रा तन्द्रा स्मृतिः क्षमा एतास्तव कलाः सर्वाः नारायणि नमोऽस्तुते। लज्जा मेधा तुष्टिपुष्टि शान्तिसम्पत्तिवृद्धयः एतास्त्वकलाः सर्वाः सर्वरूपे नमोऽस्तुते। दृष्टादृष्टस्वरूपे च तयोर्बीजफलप्रदे सर्वानिर्वचनीये च महामाये नमोऽस्तुते। शिवे शङ्कर सौभाग्य युक्ते सौभाग्यदायिनी हरिं कान्तं च सौभाग्यं देहि देवी नमोऽस्तुते। स्तोत्रणानेन याः स्तुत्वा समाप्तिदिवसे शिवां नमन्ति परया भक्त्या ता लभन्ति हरिं पतिम् इह कान्तसुखं भुक्त्वा पतिं प्राप्य परात्परं दिव्यं स्यन्दनमारुह्य यान्त्यन्ते कृष्णसन्निधिम्। अथ श्री पार्वती पञ्चकम्। धराधरेन्द्रनन्दिनी शशाङ्कमौलिसङ्गिनी सुरेशशक्तिवर्धिनी नितान्तकान्तकामिनी निशाचरेन्द्रमर्दिनी त्रिशूलशूलधारिणी मनोव्यथाविदारिणी शिवं तनोतु पार्वती। भुजङ्गतल्पशायिनी महोग्रकान्तभामिनी प्रकाशपुञ्जदामिनी विचित्रचित्रकारिणी प्रचण्डशत्रुधर्षिणी दयाप्रवाहवर्षिणी सदा सौभाग्यदायिनी शिवं तनोतु पार्वती। प्रकृष्टसृष्टिकारिका प्रचण्डनृत्यनर्तिका पिनाकपाणिधारिका गिरीशशृङ्गमालिका समस्तभक्तपालिका पीयूषपूर्णवर्षिका कुभाग्यरेखमार्जिका शिवं तनोतु पार्वती। तपश्चरी कुमारिका जगत्परा प्रहेलिका विशुद्धभावसाधिका सुधासरित्प्रवाहिका प्रयत्नपक्षपोषिका सदार्तिभावतोषिका शनिग्रहादितर्जिका शिवं तनोतु पार्वती। शुभङ्करी शिवङ्करी विभाकरी निशाचरी
नभश्चरी धराचरी समस्तसृष्टिसञ्चरी तमोहरि मनोहरि मृगाङ्कमौलिसुन्दरी सदोग्रतापसञ्चरी शिवं तनोतु पार्वती पार्वती पञ्चकं नित्यं धीयते या कुमारिका दुष्कृतं निखिलं हत्वा वरं प्राप्नोति सुन्दरम् हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्तकान्तां सुदुर्लभाम्। अथ श्री उमामहेश्वर स्तोत्रम्। उमा भगवती येयं ब्रह्मविद्येति कीर्तिता रूपयौवनसम्पन्ना वधूर्भूत्वात्र सा स्थिता नानाजातिवधूनां हि बिम्बभूता महेश्वरी यस्याः प्रसादतः सर्वः स्वर्गं मोक्षं च गच्छति इह लोके सुखं तद्वन् जन्तुर्देवादिकोऽपि वा ब्रह्मा विष्णुस्तथा रुद्र शक्राद्याः सर्वदेवताः कटाक्षपाततो यस्या भवन्ति न भवन्ति च पीनान्नतस्तनी प्रौढौ जघना च कृशोदरी चन्द्राननामीननेत्रा केशभ्रमरमण्डिता सर्वाङ्गसुन्दरी देवी धैर्यपुञ्जविनाशिनी काञ्चीगुणेन चित्रेण वलयाङ्गदनूपुरे हरिमुक्तादिसञ्जातैः कण्ठाद्याभरणैरपि मुकुटेनापि चित्रेण कुण्डलाद्यैः सहस्रशः विराजिता ह्यनोपम्य रूपाभूषणभूषणा जननी सर्वजगतो द्वष्ट्यवर्षा चिरन्तनी तया समेतं पुरुषं तत्पतिं तद्गुणाधिकं ब्रह्मादीनां प्रभुं नाना सर्वभूषणभूषितं द्विपिचरमावृतं शश्वत् अथवापि दिगम्बरं भस्मोद्धूलितसर्वाङ्गं ब्रह्ममूर्घौघमालिनं तथैव चन्द्रखण्डेन विराजितजटातटं गङ्गाधरं स्मेरमुखं गोक्षीरधवलोज्ज्वलं कन्दर्पकोटिसदृशं सूर्यकोटिसमप्रभं सृष्टिस्थित्यन्तकारणं सृष्टिस्थित्यन्तवर्जितं पूर्णेन्दुवेदनाम्भोजं सूर्यसोमाग्निवर्चसं सर्वाङ्गसुन्दरं कम्बुग्रीवं चातिमनोहरम् आजानुबाहुं पुरुषं नागयज्ञोपवीतिनं पद्मासनसमासीनं नासाग्रन्यस्तलोचनं वामदेवं महादेवं गुरूणां प्रथमं गुरुं स्वयं ज्योतिः स्वरूपं तम् आनन्दात्मानमद्वयं यतो हिरण्यगर्भोऽयं विराजो जनकः पुमान् जातः समस्तदेवानाम् अन्येषां च नियामकः नीलकण्ठममुं देवं विश्वेशं पापनाशनं हृदि पद्मेऽथवा सूर्ये वहनौ वा चन्द्रमण्डले कैलासादिगिरौ वापि चिन्तयेद्योगमाश्रितः एवं चिन्तयतस्तस्य योगिनो मानसं स्थिरं यदा जातं तदा सर्व प्रपञ्चरहितं शिवं प्रपञ्चकरणं देवम् अवाङ्मनसगोचरं
प्रयाति स्वात्मना योगी पुरुषं दिव्यमद्भुतं तमसः स्वात्ममोहस्य परं तेन विवर्जितं साक्षिणं सर्वबुद्धीनां बुद्ध्यादिपरिवर्जितम् उमासहायो भगवान् सगुणः परिकीर्तितः निर्गुणश्च स एवायं न यतोऽन्योऽस्ति कश्चन ब्रह्मा विष्णुस्तथा रुद्रः शक्रो देवसमन्वितम् अग्निः सूर्यस्तथाकाशः कालः सृष्ट्यादिकारणम् एकादशेन्द्रियाण्यन्तः करणं च चतुर्विधं प्राणाः पञ्चमहाभूत पञ्चकेन समन्विताः दिशश्च प्रदिशस्तद्वद् उपरिष्टादधोऽपि च स्वेदजादीनि भूतानि ब्रह्माण्डं च विराड्वपुः विराड् हिरण्यगर्भश्च जीव ईश्वर एव च माया तत्कार्यमखिलं वर्तते सदसच्च यच्च भूतं यच्च भव्यं तत्सर्वं स महेश्वरः। अथ श्री शिवपार्वती स्तोत्रम्। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्यावृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चिविष्णुविन्द्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुख्यैरभिवन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्जररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यामतिसुन्दराभ्यां अत्यन्तमासक्तहृदम्बुजाभ्यां अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्याम् अशुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसंभृताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां रथवाहनाभ्यां रवीन्दुवैश्वानरलोचनाभ्यां राकाशशाङ्काभमुखाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां
जनार्दनाब्जोद्भवपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्वच्छदामल्लिकदामभृद्भ्यां शोभावती शान्तवतीश्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्धहृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां भक्त्या पठेद्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। श्रीशङ्कर पार्वती देव्यार्पणमस्तु।